अथर्वणोऽध्याय श्री भगवान वाच इदं तु ते गुह्यातमं प्रवक्ष्याम्यनसूयवे ज्ञान विज्ञान सहितं यज्ञात्वा मोक्षशेषुभात् राजविद्या राजगुह्यां पवित्रमिदमुत्तमं प्रत्यक्षावगमनं धर्मं सुसुखं कर्तुरमभ्यं अश्रद्धनां पुरुषा धर्मस्यापरन्तप अप्राप्ये मा निर्वतन्ते मृत्युर्संसारवर्तमनि मया ततमिदं सर्वं जगद्भक्ते मूर्तिनां मतस्तानि सर्वभूतानि न चाहं तेषु वस्तुतः न च तमतस्तानि भूतानि पश्य मे योगमेश्वरं भूतभृन्दं च भूतस्थो ममात्मा भूतभावना यथाकाशस्तुतो नित्यं वायुर्सर्वगतो महान् तथा सर्वाणि भूतानि मतस्तानि निपधारये सर्वभूतानि कौन्तेय यान् प्रकृतिर्यान् दिमामिकां कल्पक्षये पुनस्तादि कल्पादो विसृजाम्यहं प्रकृतिर्स्वामदवष्टभ्यं विसृजामि पुनः पुनः भूतग्रामं इमं कृष्णर्मवशं प्रकृतिरेव सा न च मां तानि कर्माणि निबध्यन्ति धनञ्जय उदासीन वदासीन नमसक्तं तेषु कर्मसु मया दक्षेण प्रकृते शूयते सचराचरं हेतुज्ञानेन कौन्तेय जगद्वि परिवर्तते अवजानन्ति मां मूढां मानुषे तनुमाश्रितं परं भावमजानन्तो मम भूत महेश्वरम् मोघाशां मोघकर्माणो मोघनानां विचेतस राक्षीमासुरीं चैवं प्रकृतिर्मोहिनीं श्रिता महात्ममानस्तु मां पार्थ देवीं प्रकृतिर्माश्रिता भजन्ते न मनसो ज्ञात्वा भूतादिमभ्यं सततं कीर्तयन्तो मां यत्तंश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापण्यं यज्जन्तो मामुपासते एकत्वेन प्रकृत्वेन बहुधा विस्मतोमुखम् अहं क्रतुर्हं यज्ञं स्वाधाहमोषधं मन्त्रोऽहमेवाज्यमहम् अग्निर्हुतं पिताहमस्य जगतो माता धाता पितामह वेद्यं पवितोङ्कारं वृक्षावं यजुरेव च गतिर्भृता प्रभुर्साक्षी निवासं शरणशुद्रत प्रभुव प्रलेस्तानं निधानं बीजमभ्यं तपाहमहं वर्षं निग्रिमां सृजामि च अमृतं चैव मृत्युश्च सदसचाहम् अर्जुनं त्रैविध्या मां सोमपाभूत पापा यज्ञेष्ट्वा स्वर्गतिं प्रातयन्ति ते पुण्यमासाद्र सुरेन्द्रलोकं पश्यन्ति दिव्यां दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मृतलोकं मिशन्ति एवं त्रैधनुमपुण्णां गतागतं कामकामालवन्ते अनन्या सन्तयन्तो मां ये जनां प्रयुपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्तां च प्रभुरेव च न तु मां विजानन्ति तत्त्वेन तस्मत्तिरे यानि देववृता देवान् पितृयान्त पितृवृता भूतानि यानि भूतेज्या यान्ति मध्या जिनोति मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तुर्प्रयात्मनं यद् करोषि यद् नौषि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेयं तच्च कुरुष्व मदपर्णमम् शुभाशुभफलेरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपेष्यति।
समोहं सर्वभूतेषु न मे वीक्षितो न प्रिया ये भजन्ति तुमां भक्त्या मयि ते तेषु चाप्यहम् अपि चेद् सुदुचारो भजते मामन्येक भाग साधुरेव समन्तव्यम् सम्यग्येव शितो हि स शिप्रं भवति धर्मात्मा सस्वगच्छन्ति निगच्छति कौन्तेयं प्रतिजानीहि न मे भक्ति प्रणश्यति मां हि पार्थव्यपाश्रित्य येष्यपेषु पापयोनय स्त्रियो वेश्यास्ता शूद्रास्तेऽपि यान्ति परां गतिम् किं पुन ब्राह्मणा पुण्या भक्ता राजस्यस्ता अनित्यं सुखं लोकं मेमं प्राप्य भजस्व माम् मन्मना भव मद भक्तो मध्याजी माम नमस्कुरु माम वेशेश युक्तेव आत्मानं मत्परायण ओम तत्सदिहि श्रीमद् भगवत गीता सुप्निषु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे राज विद्या राजगुह्या योगो नाम नवमोऽध्यायः।